शुभमध्याह्नः अद्य वयं वचनं कः कौ के एकवचनं द्विवचनं तथा बहुवचनं किं शब्दस्य कः कौ के पठामः एषः सः अपि पठावः एषः समीपे अस्ति चेत् सः दूरे अस्ति चेत् अधुना एषः सर्वेषः मम समीपे अस्ति एषः सर्वेषः एषः कः एषः सर्वेषः सर्वेषः तत्र गच्छ तत्र गच्छ तत्र दूरे गच्छ दूरे हा अधुना सर्वेषः मम समीपे नास्ति मम क्वचित् दूरे अस्ति अधुना सः कः प्रश्नः अस्ति चेत् सः सर्वेषः समीपे आगच्छति चेत् एषः कः एषः सर्वेषः दूरे तदा अहं किं वदामि सः सर्वेषः उत्तमं सर्वेषः गच्छ कः कौ के एषः कः एतौ कौ एते के एषः कः उदाहरणं वयं पश्यामः एषः गजः गजः दर्शय गज दर्शय गज अर्थं किं जानन्ति वा सर्वे गज एषः एकः गजः गजस्य उदाहरणं दर्शयति भवता नाटकं कृत्वा दर्शयति दर्शयतु गजः एषः गजः गच्छ उत्तमम् एषः गजः द्वौ गजौ एषः एतौ एते एते गजाः तदनन्तरं सः गजः तौ गजौ ते गजाः कः एषः कः एषः अश्वः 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 अर्थं जानन्ति वा हॉर्स अश्व एषः कः एषः अश्वः एतौ कौ एतौ अश्वौ एते के एते अश्वाः अधुना अन्येकम् उदाहरणं पश्यामः वृक्षः वृक्षः अर्थं जानन्ति वा दर्शय वृक्षः अस्माकं सहायं करोति यस् सः वृक्षस्य नाटकं कृतः पश्यतु गच्छ वृक्ष ट्री एषः वृक्षः एतौ वृक्षौ एते वृक्षाः वानरः मंकी एषः वानरः एतौ वानरौ एते वानराः सः वानरः तौ वानरौ ते वानराः अधुना सूर्पः सूर्पः अर्थं पश्य अत्र आगच्छ भवतः दर्शय सूर्पः अत्र पश्यतु एषः सूर्पः अधुना सूर्पः तत्र तत्र अस्ति सूर्पः तत्र अस्ति मम समीपे नास्ति दूरः अस्ति अधुना अहं किं वदामि सः सूर्पः निकटे अस्ति चेत् निकटे आगच्छत एषः सूर्पः दूरे अस्ति मम समीपे नास्ति दूरे अस्ति सः सूर्पः सः सूर्पः तौ सूर्पौ ते सूर्पाः अधुना भल्लुकः जानन्ति वा भल्लुकः भल्लुकः बियर भल्लुकः भल्लुकः भल्लुकौ भल्लुकाः एकः भल्लुकः द्वौ भल्लुकौ बहु भल्लुकाः सुधाखण्डः दर्शय सुधाखण्ड दर्शय अत्र आगच्छ सुधाखण्ड दर्शय तत्र दर्शय सुधाखण्ड उत्तमं गच्छतु सुधाखण्डः एषः सुधाखण्डः
एतौ सुधा खण्डौ एते मम समीपे अधुना बहु बहु अस्ति हा एते सुधा खण्डाः शुकः शुकौ शुकाः पैरट शुकः पैरट शुकः शुकौ शुकाः बालकः अत्र आगच्छ एषः बालकः अस्ति एकः बालकः अस्ति हा अधुना द्वौ बालकौ अस्ति चेत् तत्र द्वौ बालकौ स्तः इति मनसि स्थापय द्वौ बालकौ बहु बालकः सन्ति चेत् बहु बालकाः एकः बालकः द्वौ बालकौ बहु बालकाः अधुना एषः बालकः मम समीपे अस्ति हा अधुना तत्र गच्छ सः बालकः मम समीपे नास्ति क्वचित् दूरे अस्ति सः बालकः उत्तमं गच्छतु बालकः एषः बालकः एतौ बालकौ एते बालकाः सः बालकः तौ बालकौ ते बालकाः सर्पः दर्शय सर्प अत्र आगच्छ सर्प दर्शय ध्वनिं कुर्वन्तु ध्वनिं करोतु ध्वनिं कुरु सर्प एषः सर्पः द्वौ स्वर्पौ बहु पश्यात् द्वौ स्वर्पौ बहु सर्पाः उत्तमम् अधुना के कति सन्ति पश्यतु एक द्वे त्रीणि चत्वारि बहु सर्पाः उत्तमं गच्छ अधुना कः कौके समाप्तः भवति।